नमस्ते प्रियप्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। बॉलीवुड इतिहासतारं श्री धर्मेन्द्र महोदयः बॉम्बे नगरे जुहु स्थित वसत्यां नवंबर मासस्य 24 दिने दिवंगतः आसीत्। डिसेम्बर मासस्य 8 दिने सम्पत्स्यमान 90तम जन्मदिन आघोषवेलायामेव अस्य वियोगः। श्वासस्थगितत्वेन महोदयमिमं मुम्बै ब्रीच कैंसी आदुरालये अक्टोबर मासस्य अन्तिमे वारे प्रविष्टः आसीत्। नटः इति अभिभाव्य स्वयं चलचित्र निर्माता राष्ट्रीय नेता च आसीत्। 300 परं चलचित्रेषु अभिनेतृरूपेण आगतः अयं हीमान् इति विशेषनाम्ना एव बॉलीवुड चलचित्र मेखलायां ख्यातः आसीत्। गरम घरम इति नाम्ना च स्वयं विश्रुतः आसीत् बॉलीवुड चलचित्र मेखलायाम्। 1961तमे वर्षे बॉयफ्रेंड इति चलचित्रे अभिनीय सः श्रद्धाम् अलभत। आगोलप्रेक्षकान् हठात् आकृष्ट शोला इति चलचित्रे वीरु इति कथापात्रस्य अभिनयात् परं सः बॉलीवुड चलचित्रे नायक नेतृत्वे सः आरूढवान् आसीत्। 5 वर्षाणि यावत् राजस्थान राज्ये बीकानेर लोकसभा मण्डले सः प्रातिनिध्यं कृतवान् च आसीत्। प्रथम भार्यायां चतुष्पुत्राः, द्वितीयजायायां 2 पुत्री च स्तः। अस्य द्वितीयभार्या हेममालिनी हॉलीवुड अभिनेत्री लोकसभा अंगं च भवति। आदराञ्जलयः। 2019तमे स्थापितः लोकस्य बृहत्तम सम्पन्न पादकन्दुक संघः स्पेन् राष्ट्रस्य रयल् मड्रिड् संघस्य 5 प्रभृति 10% अंशः विक्रेतुं निश्चिताय। अतीतदिने समापन्ने संघवार्षिकयोगे एव संघस्य अध्यक्षः श्री फ्लोरेंसिनो पेरेस् अप्रतीक्षित प्रख्यापनं चकार। क्लब संघस्य 1 लक्षं सजीव अंगानि सन्ति। धन्यवादः।